नमस्कारः सुप्रभातं मित्राणि। ये छात्राः संस्कृतेन बि एड् कर्तुम् इच्छन्ति तेषां कृते एषा सूचना अस्ति। तथैव ये छात्राः एव पुनः पुनः पृच्छन्ति स्म महोदय श्रीजगन्नाथसंस्कृतविश्वविद्यालयस्य शिक्षाशास्त्रे आवेदनदिनाङ्कः कदा आगमिष्यति इति। तर्हि एषा सूचना आगता एव। पश्यन्तु, शिक्षाशास्त्री बि एड् एण्ट्रन्स् टेस्ट् 2024 श्रीजगन्नाथसंस्कृतविश्वविद्यालयः पुरी। पश्यामः का सूचना अस्ति, कथम् आवेदनं करणीयं, किं किम् आवश्यकम् आवेदनसमये एव सर्वमेव पश्यामः। पश्यन्तु, एलिजिबिलिटि क्राइटेरिया किम् अस्ति। यदि भवतामेव बि ए तथैव स्नातकस्तरे 50% अस्ति चेत् आवेदनं कर्तुं शक्नुवन्ति। तथैव SC छात्राणां कृते 5% रिलैक्सेशन् अस्ति। अस्तु, एज् लिमिट् विषये यदि कथयामः, 1/8/2024 मध्ये तु 20 इयर्स् भवेत् आवेदकस्य। तर्हि 20 इयर्स् भवेत् एव। 1/8/2024 मध्ये यदि भवति चेत् 20 इयर्स्, तर्हि आवेदनं कर्तुं शक्नुवन्ति। तदेव एण्ट्रन्स् टेस्ट् विषये यदि वयं पश्यामः, सूचना आगमिष्यति। नम्बर् आफ् सीट् पश्यन्तु, 50 सीट् अस्ति, ओन्ली 50। रिजर्वेशन् विषये यदि वयं पश्यामः, 50% total seat will be filled with the SJSU student। तर्हि 50% नाम 25 सीट् SJSV श्रीजगन्नाथसंस्कृतविश्वविद्यालये छात्राः पठन्ति, तेषां कृते तु रिजर्व् अस्ति। तथैव टोटल सीट विल बी फिल्ड नॉन SJSU कैंडिडेट duly following the reservation norms SC ST PH कैंडिडेट। तर्हि अत्र स्पष्टमस्ति रिजर्वेशन् विषये। ये छात्राः तत्रैव पठन्ति स्म तेषां छात्राणां कृते 55% रिजर्वेशन् अस्ति। कोर्स् ड्यूरेशन् पश्यन्तु, 200 वर्किंग डेज अस्ति। छात्राणां कृते अपि अत्र नियमः अस्ति, मैक्सिमम 10 डेज लीव् अस्ति एकाडेमिक् इयर् मध्ये। अवेलेबिलिटी ऑफ एप्लिकेशन फॉर्म पश्यन्तु, SJSV NISTET-IN मध्ये उपलब्धमस्ति। अहमपि ग्रुप् मध्ये अस्माकं प्रेषयिष्यामि। कास्ट् ऑफ फॉर्म 800 भविष्यति। तर्हि ऑनलाइन मध्ये पेमेंट भविष्यति। SJSV श्रीजगन्नाथसंस्कृतविश्वविद्यालयस्य वेब्सैट् मध्ये लिङ्क् अस्ति, तत्रैव पेमेंट करणीयं, न तु अन्यत्र। तर्हि 800 देयं भविष्यति। कथम् ऑनलाइन पेमेंट करणीयमेव, SJSV-NICE.in मध्ये गत्वा तत्रैव पेमेंट गेट्वे अस्ति, फिलअप कृत्वा पर्सनल डिटेल तत्र एव पूरयित्वा शिक्षाशास्त्री बि एड् कोर्स् एव चयनं कृत्वा पेमेंट करणीयं। ततः एव पेमेंट रिसीप्ट् उपलब्धः भवति, तदेव डाउनलोड करणीयं। यदा आवेदनपत्र प्रेषणीयम्, आवेदनपत्रेण सह एतस्य अपि संलग्नं करणीयं, न चेत् रिजेक्ट् भविष्यति। तर्हि पेमेंट कथं भविष्यति, SJSV श्रीजगन्नाथसंस्कृतविश्वविद्यालयस्य वेब्सैट् मध्ये लिङ्क् अस्ति, तत्रैव पेमेंट कृत्वा तत्र रिसीप्ट् चिटिका प्राप्यते। तं चिटिकामेव आवेदनपत्रेण सह संलग्नं कृत्वा एव प्रेषणीयं विश्वविद्यालयं प्रति। तर्हि पश्यन्तु, सबमिशन् ऑफ एप्लिकेशन फॉर्म डिटेल्स अस्ति।
एड्रेस अस्ति application form along with the necessary documents. एड्रेस पश्यन्तु द प्रिंसिपल शिक्षाशास्त्री बीएड श्री जगन्नाथ संस्कृत यूनिवर्सिटी श्री विहार पुरी ओडिशा पिन 752003 भवन्तः रेजिस्टर्ड पोस्ट कर्तुं शक्नुवन्ति स्पीडी पोस्ट अपि कर्तुं शक्नुवन्ति। तर्हि अहं तु वदामि भवन्तः स्पीडी पोस्ट एव कुर्वन्तु। पुनः धातव्यमस्ति एड्रेस पोस्टल एड्रेस सम्यक्तया लिखनीयमेव, न चेत् गतवर्षे यथा छात्राः बहु असुविधा फेस् कृतवन्तः तथैव न भवतु। अतः साक्षात् एव त्रुटिशून्यरूपेण आवेदनपत्रं पूरयन्तु, अनन्तरं वेरिफै कुर्वन्तु, प्रेषयन्तु। यदि शङ्का अस्ति, डौट् अस्ति चेत् कमेण्ट् कुर्वन्तु, अहं तु सहयोगं करोमि। तर्हि लेखनीयमेव पोस्टल एड्रेस एन्वलप् मध्ये द प्रिंसिपल शिक्षाशास्त्री बीएड श्री जगन्नाथ संस्कृत यूनिवर्सिटी श्री विहार पुरी ओडिशा पिन 752003 सर्वे स्पीडी पोस्ट कुर्वन्तु। अन्तिमदिनाङ्क पूर्वमेव प्रेषयन्तु। यदि त्रुटयः भवन्ति, त्रुटि भवति चेत् अपि समयः यदि भवति पुनः एकवारम् आवेदनं कर्तुं शक्नुवन्ति। तर्हि किं किम् आवश्यकम् अस्ति? आवेदनपत्रेण सह सेल्फ अटेस्टेड कॉपी ऑफ सर्टिफिकेट मार्कशीट। तर्हि दशमतः आरभ्य स्नातकपर्यन्तं तत्र मार्कशीट सर्टिफिकेट एतेषां फोटोकॉपी जेरक्स् अटेस्टेड कृत्वा संलग्नं कुर्वन्तु आवेदनपत्रेण सह। तदेव डॉक्युमेंटरी एविडेंस सपोर्ट रिजर्व कैटेगरी नाम यदि आगच्छन्ति तत्रैव स्पोर्ट मध्ये स्पोर्ट्स भवतु वा एनसीसी एनएसएस अस्ति चेत्, पुनः एसी एसटी एससीबीसी ईडब्ल्यूएस मध्ये आगच्छति रिजर्वेशन सर्टिफिकेट अस्ति चेत् अत्रैव संलग्नं कुर्वन्तु, न चेत् रिजर्वेशन अपि न प्राप्यते। तर्हि रिजर्वेशन सर्टिफिकेट रिजर्वेशन प्रमाणपत्रस्य अपि व्यालिडिटी भवेत्। यदि नास्ति चेत् सहसा एव आवेदनं कुर्वन्तु, नूतनं प्रमाणपत्रं भवन्तः तथैव पश्यन्तु 3 रिसेंट पासपोर्ट साइज फोटोग्राफ्स ड्यूली अटेस्टेड। तर्हि फोटोत्रयम् आवश्यकं पासपोर्ट साइज नूतनमेव तस्य अटेस्टेड करणीयं। वन शुड बी पेस्टेड ऑन एप्लिकेशन फॉर्म। एकस्य संलग्नं करणीयम् आवेदनपत्रे, अन्य च ऐडेंटिटी कार्ड मध्ये, अन्य च एडमिट कार्ड मध्ये। पश्यन्तु 4 पॉइंट अस्ति ऐडेंटिटी कार्ड एडमिट कार्ड एतद्द्वयम् अपि पूरणं करणीयमेव स्वयमेव कुर्वन्तु, पूरणं कुर्वन्तु। तत्र फोटो अपि पेस्ट कुर्वन्तु। मनी रिसिप्ट विषये अपि अत्र स्पष्टमस्ति। एचएसपी श्री जगन्नाथ संस्कृत विश्वविद्यालय वेबसाइट मध्ये तत्र 800 पेमेंट कृत्वा ततः एव रिसिप्ट डाउनलोड कृत्वा आवेदनपत्रेण सह संलग्नं कुर्वन्तु, अनन्तरं प्रेषयन्तु। यदि पेमेंट कृतवन्तः यदि कृत्वापि रिसिप्ट आवेदनपत्रेण सह न प्रेषयिष्यन्ति तर्हि आवेदनपत्रस्य अपि रिजेक्ट भविष्यति। अतः एतत् धातव्यम्। पश्यन्तु ड्यूरेशन् अस्ति 200 अस्ति। प्रवेशिकपरीक्षा समयः घण्टाद्वयं। मोड ऑफ इवैल्यूएशन दो शिक्षाशास्त्री बीएड इज प्रोफेशनल कोर्स फॉर द संस्कृत टीचर
यतोहि प्रोफेशनल कोर्स अस्ति संस्कृत टीचर कृते शिक्षाशास्त्री BEd एतदर्थं क्वालिफै यदि एन्ट्रान्स् मध्ये क्वालिफै करिष्यन्ति नियमः अस्ति पश्यन्तु securing at least 35% मार्क्स फॉर SC/ST स्टूडेंट तर्हि 35% तु मार्क् आवश्यकमेव एन्ट्रान्स् मध्ये जे SC/ST मध्ये आगच्छन्ति 50तः 18 मार्क्स् आवश्यकं न्यूनातिन्यूनं यदि भवति चेत् क्वालिफै भविष्यति न चेत् रिजेक्ट् अनक्वालिफै तथैव ये जनरल् छात्राः सन्ति तेषां कृते अपि नियमः अस्ति 40% आवश्यकम् अस्ति ग्रुप् ए मध्ये 40% आवश्यकमस्ति जनरल् छात्राणां कृते 50तः 20 मार्क्स् एव प्राप्तव्यमेव न्यूनातिन्यूनं यदि भवति चेत् जनरल् छात्राः SCBC EWS एते सर्वे अपि उत्तीर्णाः भविष्यन्ति न चेत् रिजेक्ट् भविष्यन्ति तर्हि न्यूनातिन्यूनं 20 लब्धाङ्कम् आवश्यकं ग्रुप् ए मध्ये तदेव पश्यन्तु अन् एग्रिगेट् 53 मार्क्स् फॉर SC/ST एग्रिगेट् अपि आवश्यकम् A2E ग्रुप् मध्ये एग्रिगेट् 53 मार्क्स् आवश्यकमस्ति SC/ST छात्राणां कृते तथैव 60 मार्क्स् अस्ति आवश्यकं जनरल् कृते अदर्स् कृते नाम SCBC EWS OBC एतेषां छात्राणां कृते तु 60 मार्क् एग्रिगेट् आवश्यकं यदि भवति चेत् क्वालिफै भविष्यति क्वालिफै अनन्तरमपि किं भविष्यति तत्र कटअप् गमिष्यति अतः केवलं क्वालिफै भविष्यति चेत् भवन्तः तत्र आवेदनं क्षम्यताम् एड्मिशन् कर्तुम् एव सुविधा एव वा सुयोगः लभ्यते तथा न क्वालिफै अनन्तरमपि तत्र र्याङ्क् आगमिष्यति जेषां र्याङ्क् तु अग्रे भविष्यति तेषां कृते रिक्तस्थानानुगुणं सीट् लभ्यते पश्यन्तु OMR सीट् मध्ये प्रवेशिकापरीक्षा भविष्यति मल्टिपल चॉइस क्वेश्चन आगमिष्यति एव फुल मार्क 150 150 सर्किल तु करणीयमेव डार्क ब्लू और ब्लैक पेन तर्हि अत्र नेगेटिव मार्क नास्ति एव एग्जाम सेंटर विषये यदि वयं कथयामः यूनिवर्सिटी मध्ये प्रवेशिका परीक्षा भविष्यति एडमिट कार्ड मध्ये सूचना आगमिष्यति पश्यन्तु वेबसाइट मध्ये तो एडमिट कार्ड उपलब्ध भविष्यति 5 जून 2024 कोर्स फीज पश्यन्तु एडमिशन 10,000 भविष्यति प्रतिवर्षमेव तर्हि इम्पोर्टेण्ट् डेट् पश्यन्तु मार्च मासस्य 25 दिनाङ्कतः प्रारम्भः भविष्यति एप्रिल् मासस्य
त्रिंशत् दिनाङ्कपर्यन्तम् आवेदन एव भवति। तर्हि मार्च् मासस्य 25दिनाङ्कतः एप्रिल् मासस्य 30 दिनाङ्कपर्यन्तम् आवेदनं भविष्यति। यदि डाक्युमेण्ट् अस्ति चेत् शीघ्रमेव आवेदनं कुर्वन्तु। यदि त्रुटिः भविष्यति पुनः एकवारम् आवेदनं कर्तुं शक्नुवन्ति डेट् भवति चेत्। यदि विलम्बे आवेदनं करिष्यन्ति त्रुटिः भवति चेत् आवेदनं कर्तुमपि समर्थाः न भविष्यन्ति। अतः अहं वदामि शीघ्रमेव आवेदनं कुर्वन्तु त्रुटिशून्यरूपेण। समस्या भवति चेत् पृच्छन्तु, कमेण्ट् कुर्वन्तु, अहम् अस्मि एव भवतां सहयोगेन। आन्लैन् पेमेण्ट् अपि दिनाङ्कः अस्ति, पश्यन्तु सेम् दिनाङ्कः अस्ति आवेदनदिनाङ्कतः अन्तिमदिनाङ्कपर्यन्तमेव। 25 मार्च् मासस्य 25दिनाङ्कतः आरभ्य एप्रिल् मासस्य 25दिनाङ्कपर्यन्तं। 5 दिनाङ्क पूर्वं तु पेमेण्ट् दिनाङ्कः परिसमाप्तिः भविष्यति। अतः पेमेण्ट् शीघ्रमेव कुर्वन्तु, आवेदनं कुर्वन्तु। अन्तिमदिनाङ्क मार्च् मासस्य 30 क्षम्यताम् एप्रिल् मासस्य 30 दिनाङ्कः 30 एप्रिल् 2024। अस्तु मित्राणि, अग्रे वयं सिलेबस् विषये आलोचयामः। धन्यवादः, नमस्कारः।